मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह
त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम। मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह
त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम मृत्युना पाशदण्डाभ्यां कालेन शामया सह त्रयोदश्यां दीपदानात् सूर्यजः प्रियतां मम